श्री सुंदरकांडे एकोनषष्टितमसर्गः एतदाख्यायतस्सर्वं हनुमान् मारुतात्मजः भूयस्समुपचक्रामवचनं वक्तुमुत्तरं सफलो राघवोद्योगसुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः तपसा धारये लोकान् क्रुद्धो वा निर्दहेदपि सर्वधाति प्रवृद्धोऽसौ रावणो राक्षसाधिपः तस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती जनकस्यात्मजा कुर्यात् यत्क्रोधकलुषीकृता जाम्बवत्प्रमुखान् सर्वाननुज्ञाप्य महाहरीन् अस्मिन्नेवं गते कार्ये भवतां च निवेदिते न्यायं स्म सखा वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ अकमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा गन्तुं रावणं च महाबलम् किं पुनः सहितो वीरैर्बलवद्भिकृतात्मभिः कृतास्त्रैर्प्लवगैः सूरैर्भवद्भिर्विजयैशिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सखपुत्रं वधिष्यामि सकोदरयुधं युधि ब्रह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि सक्रचितोऽस्त्राणि दुर्निरीक्षाणि संयुगे च तान्यहं विधमिष्यामि हनिष्यामि च राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मेरुनद्धितं मया तुला विस्पृष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणीघन्यात् किं पुनस्तानि साचरान् सागरोऽप्यति याद्वीलां मन्दरः प्रचलेदपि न जाम्बवन्तं समरे कपियेदनिवाहिनी सर्वराक्षससङ्घानां राक्षसायै च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतः कपिः फनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽप्यवसीर्येत किं पुनर्युधि राक्षसाः सदेवासुरयक्षेषु गन्धर्वो रगपक्षिषु मैन्दस्य प्रतियोद्धारं संसत द्विविधस्य च्वा अस्विपुत्रौ महाभागावेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे पिता भगवत्सेकात् परमं दर्पमास्थितौ अमृतप्रासनावीतौ सर्ववानरसत्तमौ अस्मिनोर्माननार्थं हि सर्वलोकपितामहः सर्वावद्यत्वमतुलमनयो दत्तवान् पुरा वरोत्सेकेन मत्तौ च प्रमद्य महतीं च सुराणामृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेव हि संकृतौ सपाजिरजकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा वस्मि कृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः हधस्ता शिञ्चुपा वृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता
मेघलेखा परिवृता चंद्रलेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टप्ता च जानकी अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमी वपुरन्धरे तदेकवास संवीता रजोध्वस्ता तथैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तच्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधराधीना भर्तृचिन्तापरायणा अतः शय्या विवर्णाङ्गी पद्मिनी बहिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथं चिन्मृगसा भाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्थं च दर्शिता रावसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न कन्ति दशग्रीवं समहात्मा कृतागसं निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यै न तन्वङ्गी तद्वियोगश्च कर्षिता प्रतिपत्पाटशीलस्य विद्येव तनुतां गता एवमास्ति महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् इति श्रीमद्रामायणे सुन्दरकाण्डे एकोनषष्टितमः सर्गः।